जने उत्तस्थो जगन्नाथ मुक्तो जनार्दनः स्वाहा। एकांशेन तदा दुरुषेत् मधुकैटभुजात्मनोपति वीर्य पराक्रमो स्वाहा। क्रोधरक्तेक्षणं ब्रह्मणो जनितं समुत्थाय ततस्तभ्यं युधि भगवान् हरिः स्वाहा। पञ्चवर्षसहस्रबाहु प्रणवतावयति बलं मतो महामाय विमोहतो स्वाहा। तवन्तो रस्मतो विरियतामिति केशव। स्वाहा। श्रीभगवानुवाच। स्वाहा। हरितमिति मम बुद्ध्यगुभावपि स्वाहा। किमन्यते वरेणते एतावद्विवृतं मम। स्वाहा। ऋषिरुवाच। स्वाहा। किञ्चिदभ्यमिति तदा सर्वमापोमयं जगत्। स्वाहा। विलोक्यं गतो भगवान् कमलेश आवां जरु यत्र सलिलेन परिप्लुता। स्वाहा। ऋषिरुवाच। स्वाहा। एकवा भगवत् शङ्खचक्र गदा कृत्वा चक्रेण विच्छिन्य जगने शिरसीतयो। स्वाहा। एवं विश्वसम्बन्ध ब्रह्मण संस्कृता प्रभावस्य देवस्य भूय शृणु वदामि ते एम ओम। स्वाहा। પાણીની ચમચી ભરી નીચે જમીન ઉપર પધરાવી દેવી. જય જય શ્રી જગદંબાર્પણમસ્તુ. હાથની અંદર કમર કકડી લઈ લેવી. ફલગ્રહણમ. અયગિરિનંદિની નંદિતમેદિની વિશ્વ વિનોદિની નંદનુતે गिरिवर शिरोधिनि वासिनि विष्णु विलासिनि जिष्णुनुते भगवति हे सितिकण्ठ कुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते, रम्यकपर्दिनि शैलसुते મૂલતો પ્રધાન દેવીએ સ્વાહા. જેની પાસે ઘી રહેલું છે એ ત્રણ વખત ઘી પધરાવે. ઓમ એમ મહાકાલીએ સ્વાહા। ઓમ હ્રીમ મહાલક્ષ્મી સ્વાહા। ક્લીં મહાસરસ્વત્યે સ્વાહા. સફળ.